स्नानानन्तरं शुद्धाचमनीं समर्पयामि वस्त्रम् अभिवस्त्रासुधनाञ्जनशाविनेनोस्तुगाः पूजमानः अभिचन्द्राभृतवेणो हिरण्यां विश्वाः दधिनो देवसोम श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिता श्रीवासवी कन्यका परमेश्वर्यै नमो नमः वस्त्रं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेरत्सायं पुरस्तात् आयुष्यं क्रियं प्रथमं च शुभ्रं यज्ञोपवीतं वनस्पतेजः श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिता श्रीवासवी कन्यका परमेश्वर्यै नमो नमः उपवीतं समर्पयामि गन्धद्वारान्तरात्रजानित्यक्षताङ्करीक्षणीं ईश्वरीं सर्वभूतानां ताम्योपक्वये श्रियं श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिता श्रीवासवी कन्यका परमेश्वर्यै नमो नमः सुगन्धपटवासिद्रव्याणीं समर्पयामि नामभिः पूजयामि श्रीवासवाम्बायै नमः ॐ श्रीकन्यकायै नमः ॐ जगन्मात्रे नमः ॐ आदिशक्त्यै नमः ॐ देव्यै नमः ॐ करुणायै नमः ॐ प्रकृतिस्वरूपिण्यै नमः ॐ विद्यायै नमः सर्वशुभप्रदायै नमः ॐ मङ्गलायै नमः ॐ शुभाय नमः धर्मस्वरूपिण्यै नमः वैशकुलोद्भवायै नमः सर्वस्यै नमः सर्वज्ञायै नमः त्यागस्वरूपिण्यै नमः भद्रायै नमः वेदवेद्यायै नमः सर्वज्ञायै नमः सर्वपूजिताय नमः कुसुमपुत्रिकाय नमः कुसुमदत्तवत्सलाय नमः शान्ताय नमः गम्भीराय नमः शिवाय नमः सौन्दर्यनिलयाय नमः सर्वहिताय नमः शिवप्रदाय नमः विद्यामुक्ताय नमः सर्वसौख्यप्रदाय नमः सकलधर्मोपदेशकारिण्ये नमः भावारण्ये नमः विमलाय नमः उदाराय नमः अग्निप्रविष्टाय नमः आदर्शवीरमात्रे नमः अहिंसास्वरूपिण्ये नमः आर्यवैश्यपूजिताय नमः भक्तरक्षणतत्पराय नमः कृष्णनिग्रहाय नमः निष्कलाय नमः सर्वसम्पत्प्रदाय नमः दारिद्र्यसंसिन्यै नमः विकालज्ञानसम्पन्नाय नमः लीलामानसविग्रहाय नमः विष्णुवर्धनसंहारिकाय नमः सुगुणरत्नाय नमः साहसौन्दर्यसम्पन्नाय नमः सच्चिदानन्दस्वरूपाय नमः नित्यरूपप्रदर्शिन्यै नमः ॐ निगमवेद्याय नमः ॐ निष्कामाय नमः ॐ सर्वसौभाग्यदायिन्यै नमः ॐ धर्मसंस्थापनाय नमः ॐ नित्यसेविताय नमः ॐ नित्यमङ्गलाय नमः ॐ नित्यवैभवाय नमः ॐ सर्वोपाधिर्मुक्ताय नमः ॐ राजराजेश्वर्यै नमः ॐ उमायै नमः ॐ शिवपूजातत्पराय नमः ॐ पराशक्त्यै नमः ॐ भक्तिकल्पकाय नमः ॐ ज्ञाननिलयाय नमः ॐ ब्रह्मविष्णुशिवात्मिकाय नमः ॐ शिवाय नमः ॐ भक्तिगम्याय नमः ॐ भक्तिवश्याय नमः ॐ नादबिन्दुकलातीताय नमः ॐ सर्वभद्रवारिण्ये नमः सर्वस्वरूपाय नमः सर्वशक्तिमये नमः महाबुद्ध्यै नमः महाबुद्ध्यै नमः गदिताय नमः अमृताय नमः अनुग्रहप्रदाय नमः आर्याय नमः वसुप्रदाय नमः कलावत्यै नमः कीर्तिवर्धिन्यै नमः कीर्तिधर्माय नमः चिदानन्दाय नमः चिदाधाराय नमः ॐ चिदाकाराय नमः ॐ चिदालयाय नमः ॐ चैतन्यरूपिण्यै नमः ॐ चैतन्यवर्धिन्यै नमः यज्ञरूपाय नमः यज्ञफलदाय नमः तापत्रयविनाशिन्यै नमः गुणातीताय नमः ॐ विष्णुवर्धनवर्धिन्यै नमः ॐ दीर्घरूपाय नमः धीरवत्सलाय नमः दयापूर्णाय नमः अपोनिष्ठाय नमः ॐ श्रेष्ठाय नमः ॐ श्रीयुताय नमः ॐ प्रमोददायिन्यै नमः ॐ भवबन्धविनाशिन्यै नमः ॐ भगवत्यै नमः पुरसौख्यदाय नमः ॐ आश्वासदाय नमः ॐ अमृत ॐ मनोरमाय नमः ॐ सकलाभीष्टप्रदाय नमः ॐ नित्यज्ञै नमः ॐ नित्योत्सवाय नमः श्रीकन्यकापरमेश्वर्यै नमः नानाविधपरिमल पत्रपुष्पाक्षतानि समर्पयामि ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो नमः रामावः जातवेदो लक्ष्मीनवगामिनीं यस्यां हिरण्यमिन्द्रजङ्गां शम्भुजानः अश्वपूर्वामृतमद्यामस्मिनादप्रबोधिनी श्रीदेवी पट्वजे श्रीर्मादेवीं चतां कांसोः स्थिरां हिरण्यप्राकारामार्जां वृन्तीं दुर्गां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेव पट्वजे श्रियं चन्द्रां प्रभासां यशमाजवन्तीं श्रीं लोके देवकृष्णां धारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण शतां त्वामृणे आदित्यवर्णे तपसोऽपि जातो वनस्पतिस्तव वृक्षोदविद्वा तस्य फलानि तपसानन्दमायान्तरायाश्च भाग्यां लक्ष्मीः उपैतुमान्देवशकीर्तिश्चानिनासा प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शत्रुपासामनां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्मलमेकवान् यन्त्रद्वारान्तरक्लेशानित्यकृष्णां करीशिनीम् ईश्वरीं सर्वभूतानां तामेव पट्वये श्रियं मनसः काममाभूतिं
सुवर्णामेव मालिनी सूर्यां हिरण्मयीं लक्ष्मीं जागरेव मावा आर्द्रां यकर्णीं यष्टिपिङ्गलां पद्ममालिनी हिरण्मयीं लक्ष्मीं जागरेव मावा तामावा जागरेव लक्ष्मीं नवगामिनीं हिरण्यं प्रभुतं गावो दास्यो विश्वां विन्देयं पुरुषाणां यशोवारुयाता जन्म श्रियं नमस्ते महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री महाकाल महालक्ष्मी महासरस्वती स्वरूपिता श्री वासवी कन्यका परमेश्वरी नमो नमः नानाविध परिमल पुष्पाक्षरान् समर्पयामि धूपं वनस्पत्योद्भवैर्येन नानागन्धैः संयुतः आग्रह्य सर्वदेवानां धूपोऽयं प्रतिरुच्यते श्री महाकाल महालक्ष्मी महासरस्वती स्वरूपिता श्री वासवी कन्यका परमेश्वरी नमो नमः दीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीं समर्पयामि नैवेद्यम् श्री वासवी कन्यका परमेश्वरी नमो नमः नैवेद्यम् उदयस्वास्माकं देवोत्तमादिगोचरा देवैस्तस्वर्गस्वत्वरे ताम्बूलं समर्पयामि ताम्बूलं चर्वणानन्तरं शुद्धाचमनीं समर्पयामि नैवेद्यम् साष्टांग नमस्कारान् समर्पयामि पुनः पूजा